ఓం శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశ్రిన్వన్నోతిభిశ్రీరసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవౌతో తైషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః. యా తయుషు శివతమా శివం బభూవ తే ధనుః. శివాశరప్యాయాతభతయా నో రుద్రమృణయ. యా తే రుద్ర శివా తనూరఘోరా పాపకాశినీ. తయా నస్తనువాసంతమయా గిరిశంతాభిచాకషీ. యామిషుం గిరిశంతహస్తే బిభర్చస్తవే. శివాంగిరిధృతాం కురు మాహిగుం శ్రీః పురుషం జగత్. శివేణ వచసా త్వా గిరిసాచ్ఛావదామసి. యథా నః సర్వమిజ్జగదయక్ష్మగుం సుమనా అసద్. అద్యవోచదధిభక్తా ప్రథమౌ దేవ్యోభిషగ్. అహీగుశ్చ సర్వాన్ జంభయన్ సర్వా ఆశ్చయాదు ధాన్యః. అసౌ వ్యస్తామ్రో అరుణౌత భభృస్సు మంగళః. ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वै शागुं हेडईमहे. असुव्यो वसर्पथि नीलग्रीभो विलोहितः. उतैनं गोपादृशन्नदृशन्नदहार्यः. उतैनं विश्वा भूतानि स दृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे. अथो ये अस्य सत्त्वा नोहं तेभ्यो करन्नमः. प्रमुञ्च धन्वनत्वमुभयोरात्नियोर्ज्याम्. यास्तते हस्तैषवः पराता भगवो वप. अवतत्य धनुस्त्वगुं सहस्राक्षसुदेषु दे. निशीर्य शल्याणाम् मुखा शिवो नः सुमना भव. विज्जन्धनुक्कपर्तिनो विशल्यो बाणवागुम् उत. अनेसन्नस्ते शव आभुरस्य निषङ्गतिः. याते हेतिर्मीडुष्टवहस्ते बभूव ते धनुः. तयास्मान् विश्वदस्त्वमयक्ष्मया परिभुजा. नमस्ते अस्वायुधायानातताय दृष्टवे. उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने. परिते धन्वनो हेतिरस्मान् पृणक्तु विश्वतः. अथो येषु दुष्टवारे अस्मन्निदेहितम् शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ओम हर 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 ओम. नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंघाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः सत्याय च भैर्याय च नमः जगत्याय च प्रभाख्याय च. त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्. तञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतश्च मे विश्वञ्च मे महत्तमतं विश्च मे ज्ञात्रञ्च मे सूश्च मे प्रदूश्च मे श्रेयञ्च मे लयश्च मरुदञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे
जीवातुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे वेदसे सुनपामसोमराधिहतो निदहादिवेदः सरपरदुर्गानि विश्वानावेव सिन्धुं दुरिताद्यग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वा ऊष्टपृथिवी बहुलान उर्वे भवातो गायतनयाय संयो विश्वानिनो दुर्गः जातवेदस्यन्दन्ननावादुरितादिपर्षि अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यविदातनूनाम् प्रदनायतगुं सहमानमुग्धमग्निगुं परमार्थनस्तात् सरपरिषदुर्गानि विश्वासामद्देवो दुरिताध्यग्निः रत्नोऽधिकमीढ्योत्फलेर्धनार्थो दानभ्यद्वदस्ते स्वाञ्चाग्नेर्धर्मम् विप्रयस्वात्मभ्यम् ददो भगवायुधस्व गोभिर्दुष्टमहिजो निषिद्धम् तवेन्द्रविष्णोरणुसञ्चरेम नागस्य पृष्ठभुविसम्पदा नो वैष्णवीम् लोकहेमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि अन्नो दुर्गे प्रचोदयात् कर्मणा प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेणाखं निहितं गुहायां विभ्राजते तद्यतयो विशन्ते वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ये ब्रह्मलोके सुपरान्तकाले परामृतात्मनिमुच्यन्ते सर्वे दखं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसग्रस्तम् तत्रापि दघ्नं गगनं विशोकस्तस्मिन् यदन्तस्तदुपादितव्यम् यो वेदादो स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्वयः परस्य महेश्वरः यदक्षरपदभ्रष्टं मात्राहीनं तयद्भवेत् तत्सर्वं संविधां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्तदा ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मया वासोऽयमिति मां मत्वा क्षमत्वता ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षता ईश्वरः हरिः ओं तत्सत् ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः अंबिकतनया
गुण गाए राम भक्त महावीर हनुमान। समस्त लोका सुखिनो भवन्तु। समस्त लोका सुखिनो भवन्तु। समस्त लोका सुखिनो भवन्तु। शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।